नमो नमः। संस्कृतभारत्याः व्याख्यानमालायाः कृते सर्वेषां कृते स्वागतम्। अद्य वयं व्याकरणाध्ययनस्य प्रयोजनम् इति विषये किञ्चित् चर्चां कुर्मः। व्याकरणाध्ययनस्य प्रयोजनम् इत्युक्ते कस्य व्याकरणस्य अध्ययनस्य प्रयोजनम् इति प्रश्नः सहजतया उद्भवति। संस्कृत व्याकरण अध्ययनस्य किं प्रयोजनम् इति अद्य चर्चा क्रियते। आदौ संस्कृत व्याकरणस्य नित्यस्मरणीयाः अत्यन्तं प्रधानाः त्रयः ऋषयः वर्तन्ते, तेषां स्मरणं कुर्मः। वाक्यकारं वररुचिं, भाष्यकारं पतञ्जलिं, पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयम्। पाणिनिः, पतञ्जलिः, कात्यायनः इति त्रयः मुनयः। एते संस्कृतव्याकरणस्य अत्यन्तं प्रधानाः। संस्कृतव्याकरणस्य नामान्तरणम् अस्ति त्रिमुनि इति। अत्र त्रयाणामपि मुनीनां समानप्राधान्यं वर्तते। तत्रापि संस्कृतव्याकरणे कश्चन विशेषः वर्तते। पूर्वतनानाम् अपेक्षया अनन्तरम् आगताः मुनयः अत्यन्तं श्रेष्ठाः। कथमित्युक्ते पाणिनेः अपेक्षया कात्यायनस्य वचनस्य प्राधान्यं, तेषां योग्यताविषये प्राधान्यता इति नास्ति, तेषां वचनस्य विषये प्रामाण्यता। पाणिनेः वचनस्य अपेक्षया कात्यायनमुनेः अधिकप्राधान्यता दीयते। कात्यायनमहर्षेः वचनादपि बलीयः भवति पतञ्जलिमहर्षेः वचनं। पाणिनिः सूत्रकारः, कात्यायनः वार्तिककारः, भाष्यकारः भवति भगवान् पतञ्जलिः। एतादृशसम्प्रदायः अन्यत्र अस्मभ्यं न दृश्यते। अतः संस्कृतव्याकरणम् अत्यन्तं विशिष्टम् इति अस्माभिः चिन्तनीयम्। मुनीनाम् उत्तरोत्तरं प्रामाण्यम् इति। इदानीम् अहं यान् विषयान् वदामि, एते विषयाः पण्डितानां कृते न। ये इदमिदानीं संस्कृतप्रपञ्चं प्रविष्टवन्तः, तत्र संस्कृतं किञ्चित् वक्तुं शक्नुवन्ति, किञ्चित् संस्कृताध्ययनरुचिमन्तः भूत्वा संस्कृतं श्रोतुमिच्छन्ति, संस्कृतविषये ज्ञातुमिच्छन्ति, तेषां कृते संस्कृतव्याकरणविषये किञ्चित् परिचयः मया क्रियते। अतः अहं संस्कृतव्याकरणस्य अध्ययनप्रयोजनम् इति विषये किञ्चित् वक्तुम् उद्युक्तः अस्मि। तत्रापि इदानीन्तनकालस्य कृते संस्कृतव्याकरणाध्ययनस्य किं प्रयोजनम् इति विषये मया अधिकस्पर्शः न क्रियते। संस्कृतव्याकरणस्य उद्देश्यं किं, संस्कृतव्याकरणस्य प्रणेतारः अथवा अभिवर्धकाः ये मुनयः आसन्, तेषां मनसि किम् आसीत् इति विषयः अत्यन्तं प्रधानः। तद्विषयम् अज्ञात्वा वयम् इदानीन्तनकालम् अनुसृत्य यदि वयं समन्वयं कर्तुं गच्छामः, तत् अन्यथा स्यात्। अतः अहम् आदौ संस्कृतव्याकरणस्य विषये, संस्कृत अध्ययनस्य प्रयोजनविषये पूर्वतनऋषयाः किं मनसि निधाय व्याकरणपरम्परायाः उन्नयनं कृतवन्तः इति विषये किञ्चित् स्प्रष्टुम् इच्छामि अद्य। अतः पाणिनिं, कात्यायनं, पतञ्जलिञ्च वयं यदा पश्यामः, तदा पतञ्जलिमहर्षिः व्याकरणाध्ययनस्य प्रयोजनविषये अत्यन्तं विस्तृततया अवोचत्। पतञ्जलिः महाभाष्यं रचितवान् इति विषये भवन्तः सर्वे अपि ज्ञानवन्तः। महाभाष्ये पतञ्जलिमहर्षिः प्रथमाध्याये एव व्याकरणाध्ययनस्य प्रयोजनं प्रतिपादयति।
किमर्थम् इत्युक्ते सर्वे अपि प्रयोजनम् इच्छन्ति। एतदध्ययनेन किं प्रयोजनम्, एतत् कार्यकरणेन किं प्रयोजनम् इति सर्वेषां मनस्सु भवत्येव। अतः यदि आदौ प्रयोजनं जानाति तर्हि प्रवृत्तिं दर्शयति। अतः पतञ्जलिमहर्षिः पस्पशाह्निके इत्युक्ते प्रथमाध्याये एव, प्रथमे आह्निके एव व्याकरणाध्ययनस्य प्रयोजनम् अत्यन्तं विस्तृततया अवोचत्। सः महर्षिः किम् अवदत् इति विषये किञ्चित् विचारयामः। सः किमर्थं व्याकरणाध्ययनस्य प्रयोजनं वक्तुं प्रारब्धवान् इत्युक्ते तदा काचन विशिष्टा स्थितिः उत्पन्ना आसीत्। पूर्वकल्पे सर्वे अपि उपनीताः आदौ वेदाङ्गानि सम्यक् अधीत्य तत्रापि व्याकरणं गभीरतया अध्ययनं कृत्वा ततः पश्चातेव वेदाध्ययने प्रवृत्ताः भवन्ति स्म। किन्तु कालक्रमे सः क्रमः लुप्तः अभवत्। ते सर्वे उपनयनसमनन्तरं गुरुकुलं गत्वा वेदाध्ययनं कृत्वा वेदाध्ययनसमनन्तरम् एवं वदन्ति स्म, वेदादेव वैदिकाः शब्दाः सिद्धाः, लोकाच्च लौकिकाः, निरर्थकं व्याकरणम् इति बहवः वदन्ति स्म। इत्युक्ते वयं वेदाध्ययनं कृतवन्तः, अतः वयं वेदं सम्यक् जानीमः। वेदे विद्यमानाः शब्दाः सर्वे अस्मभ्यं परिचिताः। वयं संस्कृतेनैव वदामः इति कारणात् संस्कृतलौकिकशब्दाः सर्वे अपि अस्माकं हस्तगताः वर्तन्ते। अतः इतः परं व्याकरण अध्ययनस्य किं प्रयोजनं, व्याकरणाध्ययनस्य अपेक्षा नास्ति इति उक्त्वा ते गुरुकुलात् बहिरागत्य ते शीघ्रं वक्तारो भवन्ति। इत्युक्ते ते सर्वे गृहस्थाश्रमं प्रविश्य अन्यत्र अध्यापकाः भवन्ति अथवा अन्यत् किञ्चित् किमपि ते कर्तुं प्रवर्तन्ते। तादृशसन्दर्भे तादृशेभ्यः विप्रतिपन्नमतिभ्यः इत्युक्ते अन्यथा कुमार्गे वा अथवा अमार्गे वा चिन्तयन्तः ये वर्तन्ते तेषां कृते सुहृत् भूत्वा मित्रम् इव पतञ्जलिमहर्षिः बोधनम् अकरोत्। व्याकरणाध्ययनेन अस्ति महत् किञ्चित् प्रयोजनम्, अतः अस्माभिः अवश्यमेव व्याकरणम् अध्येयं, व्याकरणाध्ययनात् महत् प्रयोजनं सिद्ध्यति इति महर्षिः उपदेशम् अकरोत्। तत्र पतञ्जलिः पञ्च प्रधानप्रयोजनानि प्रतिपादयति। तदनन्तरं 13 गौणप्रयोजनानि अपि प्रतिपादितवान् अस्ति। तदानीन्तनकालः कीदृशः, पतञ्जलिमहर्षिः यदुपदिष्टवान् तादृश उपदेशः केभ्यः कृतः इति अपि एकवारम् अवलोकनीयं स्यात्। किमर्थमित्युक्ते पतञ्जलिमहर्षिः तदा ये वेदाध्ययनं सम्पाद्य व्याकरणम् अपठित्वैव तिरस्कारभावात् वा अथवा अनादरात् वा व्याकरणस्य महत्त्वम् अनवगत्य वा ये गुरुकुलात् बहिर्गच्छन्ति स्म तान् उद्दिश्य सः उक्तवान्। तदा समाजे अधिकांशजनाः वेदाध्ययनं कुर्वन्ति स्म, शास्त्राध्ययनेषु वा अन्यत्र वा पाठनादिषु वा प्रवृत्ताः भवन्ति स्म। तादृशसन्दर्भे पतञ्जलिः व्याकरणाध्ययनस्य प्रयोजनम् उपदिष्टवान् अस्ति। अनन्तरञ्च तादृशसन्दर्भे इदानीं वयं यादृश्यः विद्याः पश्यामः तादृशविद्याः तदा नासन्। वेदाध्ययनमेव प्रधानं, तस्य अनुष्ठानमेव जीवनविधानम् आसीत्। तादृशसन्दर्भे व्याकरणाध्ययनेन वेदं ये अधीतवन्तः तेभ्यः कीदृशप्रयोजनं समागच्छति इत्येव तेषां मनसि आसीत्। अतः तदेव ते उपदिष्टवन्तः।
अनन्तरञ्च एतदस्माभिः अवश्यमेव अवधर्तव्यं यत् व्याकरणं वेदाङ्गत्वेन परिगणितमस्ति। षट्सु वेदाङ्गेषु अन्यतमं व्याकरणम् इत्युक्ते वेदार्थज्ञाने व्याकरणस्य प्रधानप्रयोजनं वेदार्थज्ञापनार्थमेव व्याकरणम् इति अपि वक्तुं शक्नुमः। तदेव तस्य प्रधानप्रयोजनम्। अतः वेदाङ्गतया उपदिष्टस्य अस्य व्याकरणस्य प्रयोजनानि वेदसम्बद्धान्येव भवन्ति। तद्वयं स्पष्टतया पतञ्जलिमहर्षेः उपदेशे द्रष्टुं शक्नुमः। रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति महर्षिः वदति। तत्र पञ्चप्रयोजनानि आदौ उक्तानि। तत्र बहुवचनं प्रयुज्य अनन्तरञ्च वदति तत्र रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति। तत्र प्रयोजनम् इति एकवचनस्य प्रयोगे अपि किञ्चित् औचित्यम् अस्ति इति ज्येष्ठाः अस्मान् उपदिशन्ति। तत्र च विशेषतया एकशेषः करणीयः इत्युक्ते प्रयोजनम् इत्यादि बहूनां प्रयोजनानां समाहारत्वेन एकशेषः अपि बहुवचनस्य विषयं बोधयति इति तत्र समाधानं कृतवन्तः। अतः प्रयोजनम् इति कथनमात्रेण तत्र दोषः नास्ति। प्रयोजनानि प्रवर्तकानि अथवा फलानि इति स्वीकर्तुं शक्नुमः। व्याकरण अध्ययनस्य पञ्चफलानि वर्तन्ते। तानि च रक्षा ऊहा आगम लघ्वसन्देहाः प्रयोजनम् इति। अतः एतानि फलानि। इदानीम् एकैकं वयं किञ्चिदिव अवलोकयामः। तत्र सः प्रधानतया वदति रक्षार्थं वेदानाम् अध्येयं व्याकरणम् इति। वेदानां रक्षार्थं व्याकरणम् अध्येयं। वेदानां रक्षणं व्याकरणात् भवति। तत् कथं भवति इत्युक्ते यः आगम लोप आदेशान् सम्यक् जानाति सः एव सम्यक् वेदपदानाम् उच्चारणं सम्यक् कर्तुं शक्नोति। अन्यथा सः वेदपदानाम् उच्चारणे अन्यथा सः कुर्यात्। अतः लोप आगमादिविषये यः सम्यक् जानाति सः सम्यगेव वेदपदानामपि प्रयोगं कर्तुं समर्थः भवति इति तस्य आशयः। तस्य वयम् एकवारं पश्यामः पश्पसान्निके किं तेन उपदिष्टम् इति। अत्र पश्यन्तु। इदानीं देवा अदुहत इति एकं वाक्यं। देवाः अदुहत इति एतत्तु लौकिकं वाक्यं। तत्र वेदे प्रयोगः अस्ति अदुह्र इति। सामान्यतः यः लोके संस्कृतज्ञः अथवा संस्कृतसम्भाषणं करोति सः वेदे अत्र दोषः अस्ति अदुहत इत्येव भवति, अदुह्र इति भवितुं नार्हति इति विचिन्त्य तत्रापि अदुहत इति प्रयोगं कुर्यात्। तदा महान् अनर्थः भवति। यतोहि वेदः अस्माभिः न परिवर्तनीयः। तत्र परिष्कारे अस्माकं न अधिकारः। अनन्तरं वेदस्य यथार्थस्वरूपस्य रक्षणमेव अस्माकं कर्तव्यम्। अयञ्च वैदिकव्याकरणम् अज्ञात्वा लोकव्यवहारमात्रेण सः अदुह्र इत्यत्र अदुहत इति भवितव्यम् इति चिन्तयति चेत् महान् दोषः भवति। तत्र अदुहत इत्यत्र तकारस्य लोपः अपि अस्ति, रेफस्य इत्युक्ते र इति अक्षरस्य आगमः अपि अस्ति। एतद्द्वयमपि सः न जानाति चेत् अवश्यमेव दोषमाचरति। अतः
यः तावत् व्याकरणस्य नियमान् सम्यक् जानाति तर्हि बहुलं छन्दसि इत्यादि छन्दस्सम्बद्ध इत्युक्ते वेदसम्बद्धसूत्राणां ज्ञानमपि सम्पादयति तर्हि सः अवश्यमेव सम्यक् वेदोच्चारणं कर्तुं पारयति। अतः अवश्यमेव व्याकरणं वेदाध्येतृणा अपि करणीयमेव। वेदसंरक्षणार्थं व्याकरणम् अत्यन्तम् आवश्यकम्। अतः वैयाकरणः प्रथमः पण्डितः इति उच्यते। प्रथमः इत्युक्ते प्रधानः इति अर्थं स्वीकर्तुं शक्नुमः। नाम अन्यशास्त्रपण्डितेषु एषः प्रधानः भवति। अन्यशास्त्रविद्वांसः अपि व्याकरणशास्त्रम् अधीत्य एव अन्यशास्त्राणि पठन्ति स्म। नाम व्याकरणं सर्वोपकारकम्। अतः व्याकरणस्य प्राधान्यं प्रतिपादितम् इति। इदानीं द्वितीयम् एकं प्रयोजनं वयं पश्यामः। इदानीम् एतदस्ति ऊहः इति। ऊहः कथम् इत्युक्ते तत्रापि ते विवरणं यच्छन्ति। ऊहः खल्वपि न सर्वैः लिङ्गैः न च सर्वाभिः विभक्तिभिः वेदे मन्त्राः निगदिताः ते च अवश्यं यज्ञगतेन पुरुषेण यथाहितं विपरिणमयितव्याः इति वदति। इत्युक्ते यागेषु प्रकृतियागाः विकृतियागाः इति द्विविधाः यागाः वर्तन्ते। प्रकृतियागः इत्युक्ते साङ्गोपाङ्गतया उपदिष्टाः यागाः। विकृतियागाः इत्युक्ते सामान्यतया उपदिष्टाः यागाः। तत्र उपाङ्गादीनां विवरणं तत्र न भवति। तत्र मीमांसकाः वदन्ति प्रकृतिवत् विकृतिः करणीया इति। प्रकृतियागं दृष्ट्वा विकृतियागे तस्य अनुसरणं करणीयं। प्रकृतियागे यथा मन्त्राः उक्ताः तदाधारेण तादृशमन्त्राः उपदेष्टव्याः अथवा वक्तव्याः इति तत्र आशयः। तत्र एकं मन्त्रं वयं पश्यामः। तत्र अग्निसम्बद्धयागे अग्नये त्वा जुष्टं निर्वपामि इति। अग्नये त्वा जुष्टं निर्वपामि इति मन्त्रः। अत्र एतत् प्रकृतियागे अस्ति। नाम अग्निसम्बद्धयागे एतस्य विवरणमस्ति, अनन्तरम् उपदेशः अपि अस्ति, तस्य विनियोगविधिः अपि अस्ति। कश्चन सूर्यसम्बद्धः सौरः यागः अस्ति, सः विकृतियागः। तत्र सूर्यसम्बद्धः मन्त्रः नोपदिष्टः। प्रकृतिं दृष्ट्वा भवन्तः विकृतियागं कुर्वन्तु इत्येव तत्र निर्देशः दत्तः। तस्मिन् सन्दर्भे किं करणीयम् इत्युक्ते सूर्यसम्बद्धमन्त्रः तत्र एवमेव निर्मेयः। तदा यः व्याकरणं न जानाति सः किं वा कुर्यात्? ओहो, अग्नये इति अस्ति, अतः सूर्यये इति रूपं स्यात् इति सः कदाचित् तादृशमन्त्रं वदेत्। तदा महान् अनर्थः एव भवति। यः व्याकरणं जानाति सः सूर्यशब्दः अकारान्तः, अग्निशब्दः इकारान्तः, अतः तत्र अग्नये इति रूपं भवति, अत्र सूर्याय इति रूपं भवति इति स्पष्टं जानाति। अतः व्याकरणज्ञानं न भवति चेत् यज्ञयागादिषु तत्रापि विकृतियागेषु सः सम्यक् मन्त्रान् उच्चारयितुं न शक्नोति। अतः ऊहः करणीयः। ऊहस्थानेषु व्याकरणम् अत्यन्तम् उपकरोति। व्याकरणज्ञानेन विना तत्र सम्यक् वेदोच्चारणम् अथवा मन्त्रोच्चारणं न सिद्ध्यत्येव इति पतञ्जलिमहर्षिणा उक्तम्। इदानीं तावत् वदति आगमः इति तृतीयप्रयोजनविषये वयं प्रविशामः। आगमः अत्र प्राचीनम् एकं वचनम् उद्धरति पतञ्जलिमहर्षिः। किं? ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदो अध्येयो ज्ञेयश्च इति। निष्कारणः धर्मः अयम् अवश्यमेव करणीयः अनिवार्यः धर्मः। किम्? उपनयनादन्त अनन्तरं वेदः अध्येयः, नाम वेदस्य
गुरुमुखात् अध्ययनं करणीयं। केवलं कण्ठस्थीकरणमेव न ज्ञेयश्च। अध्ययनस्य यावत् प्राधान्यमस्ति तथैव अर्थज्ञानस्यापि तावदेव प्राधान्यमस्ति। अयं निष्कारणः धर्मः, अवश्यमेव करणीयः धर्मः। तदा वेदार्थज्ञानार्थं व्याकरणम् अवश्यम् अपेक्षितमेव। यदि व्याकरणज्ञानेन विना पदस्य अर्थस्य पदार्थस्य च ज्ञानं कथं वा सिद्ध्यति? अतः पदार्थज्ञानार्थं व्याकरणम् अपेक्षितम्। अत्रैव पतञ्जलिमहर्षिः वक्तुमिच्छति, भोः, इदानीं यागादिमन्त्राणाम् अध्ययनेन तस्य अर्थग्रहणेन तदनुष्ठानेन च स्वर्गः प्राप्यते। स्वर्गः तस्य फलम्। अनन्तरं वेदान्तः वर्तते, उपनिषत्। उपनिषदध्ययनेन तदर्थग्रहणेन ज्ञानवान् भूत्वा सः मोक्षमपि प्राप्नोति। मोक्षः चतुर्षु पुरुषार्थेषु अत्यन्तं वरणीयः, अत्यन्तम् आश्रयणीयः। अतः मोक्षः अपि व्याकरणाधीनः अस्ति। मोक्षप्राप्तये अपि व्याकरणम् उपकरणमस्ति। अतः उपनिषदर्थग्रहणे अपि व्याकरणम् अत्यन्तम् अपेक्षितम्। अतः वेदार्थज्ञाने व्याकरणमेव शरणम्। अतः व्याकरणम् अध्येयम् इति सः अध्ययनस्य प्रयोजनम् अनुवर्तयति। वयम् अग्रिमप्रयोजनस्य विषये इदानीं चिन्तयामः। लघ्वर्थं च अध्येयं व्याकरणं। लघ्वर्थं च अध्येयं व्याकरणम्। पूर्वम् एवम् अभवत्। एका कथा श्रूयते। देवलोके इन्द्रः व्याकरणाध्ययने प्रवृत्तः अभवत्। तस्य गुरुः बृहस्पतिः। बृहस्पतिम् आश्रित्य इन्द्रः व्याकरणाध्ययनं प्रारब्धवान्। अहोरात्रं पठनं। तत्र दिव्यं वर्षसहस्रं समाप्तं। नाम देवतानाम् 1,000 वर्षाणि अतीतानि। बृहस्पतिः प्रतिदिनं प्रत्येकस्यापि पदस्य विवरणं ददाति स्म, तस्य रूपाणि च वदति स्म, तस्य विषये व्याख्यानं च करोति स्म। प्रतिपदम् एकैकं पदं स्वीकृत्य व्याख्यानं करोति स्म। तत्र शिष्यः अस्ति देवेषु श्रेष्ठः इन्द्रः। वक्ता अस्ति बुद्धिमत्सु अत्यन्तं श्रेष्ठः बृहस्पतिः। कालः अस्ति महान्, इत्युक्ते देवतानाम् 1,000 वर्षाणि। तथापि नान्तं जगाम। तस्य समाप्तिः न अभवत्। तर्हि तादृशस्थितौ अस्मादृशाः सामान्याः मानवाः कथं वा शब्दानां विषये ज्ञातुं शक्नुवन्ति? तत्र उच्यते व्याकरणमेव अत्यन्तं लघूपायः। एतदपेक्षया अन्यः लघुतमः उपायः नास्त्येव। अतः व्याकरणज्ञानेन सुलभतया शब्दानां सम्पूर्णज्ञानं भवति। उदाहरणमेकं पश्यामः। अतोभिस ऐस् इति एकं पाणिनीयं सूत्रम्। अत्र भिस् इति प्रत्ययस्य स्थाने ऐस् इति आदेशः भवति अकारान्तानाम् इति सामान्यः अर्थः। एतस्य सूत्रस्य अवगमनेन ज्ञानेन वयम् अकारान्तस्य भिस् इत्युक्ते तृतीयाविभक्ति बहुवचनस्य सर्वाणि रूपाणि ज्ञातुं शक्नुमः। केवलम् एकस्य सूत्रस्य साहाय्येन। इतोपि लघूपायः कथं वा सिद्ध्यति? केवलं रामशब्दस्य ज्ञानमात्रेण वयम् अकारान्तपुल्लिङ्गशब्दानां
सर्वेषामपि ज्ञानं वयं प्राप्नुवन्तः स्मः। अतः यदि रामशब्दं वयं जानीमः, कलशः, घटः, ग्रामः इत्यादीनां सर्वेषामपि ज्ञानं वयं प्राप्नुमः। तथैव अत्रापि केवलम् एकस्य सूत्रस्य ज्ञानेन तादृशानां बहूनां शब्दानां सम्यक् ज्ञानं भवति, स्पष्टं ज्ञानं भवति, शङ्कारहितं ज्ञानं भवति। अतः व्याकरणमेव अत्यन्तं लघूपायः अस्ति इति पतञ्जलिः अवोचत्। अग्रिमप्रयोजनविषये वयं प्रविशामः। पश्यतु, असन्देहार्थम् अध्येयं व्याकरणम् इति। नाम स्पष्टतासम्पादनार्थम् इति वयं वक्तुं शक्नुमः। स्पष्टतासम्पादनार्थं व्याकरणम् अध्येयं। कथम् इत्युक्ते महाभाष्यकारः एव एकम् उदाहरणं ददाति। किमित्युक्ते स्थूलपृशतीम् अनड्वाहीम् आलभेत इति एकं वाक्यं। तत्र स्थूलपृशतीम् अनड्वाहीम् आलभेत। अनड्वाही गौः, धेनुः इत्यर्थः। तत्र स्थूलपृशती इति शब्दस्य अयं समासः इति कृत्वा द्विधा विग्रहवाक्यं कर्तुं शक्यते। तत्र स्थूलानि पृशन्ति यस्याः सा स्थूलपृशती इति एकं रूपं वक्तुं शक्नुमः। स्थूलाचासौ पृशति च स्थूलपृशति इति कर्मधारया समासमपि कर्तुं शक्नुमः। बहुव्रीहिसमासमपि कर्तुं शक्नुमः। यदि वयं कर्मधारयसमासरूपेण अर्थं स्वीकुर्मः तदा स्थूला च असौ पृशती च। स्थूला एषा धेनुः स्थूला भवेत् इत्युक्ते दृढा, परिपुष्टा भवेत्। अनन्तरं पृशती च। पृशत् शब्दस्य बिन्दुः इति अर्थः। तत्र शरीरे तस्याः शरीरे बिन्दवः भवेयुः इति अर्थः। नाम सा गौः स्थूला भवेत्, तथैव बिन्दुयुक्ता अपि भवेत्। तादृशी गौः यज्ञार्थं ग्राह्या इत्यर्थः। तर्हि बहुव्रीहिसमासं स्वीकुर्मः तर्हि यस्याः शरीरे गवी स्थूलबिन्दवः भवन्ति तादृशगौः स्वीकरणीया इत्यर्थः आगच्छति। तदा कः भेदः इत्युक्ते यदि बहुव्रीहिसमासं स्वीकुर्मः सा गौः कृशा वा भवतु स्थूला वा भवतु, किन्तु तस्यां विद्यमानाः बिन्दवः चिह्नानि तत्र स्थूलाः भवेयुः। किन्तु कर्मधारयसमासं यदि स्वीकुर्मः तर्हि गौः स्थूला स्यात्, बिन्दुः कथञ्चिदपि भवितुमर्हति। एतादृशसन्दिग्धावस्था यज्ञादिषु न भवेदेव। असन्दिग्धावस्था असंशयः भवेत्। तर्हि संशयनिवारणं कः वा कर्तुं शक्नोति? तस्मिन् सन्दर्भे वैयाकरणः एव कर्तुं शक्नोति। यतोहि तत्र स्वरज्ञानेन तत्र अवश्यमेव निर्णयः कर्तुं शक्यते। तत्र स्वरः पूर्वप्रकृतिस्वरः इत्युक्ते तस्य समस्तपदस्य पूर्वपदं यद्वर्तते प्रथमपदं स्थूल इति तत्र उदात्तस्वरः उक्तः। यदि पूर्वपदस्य स्वरः भवति, प्रकृतिस्वरः भवति, तर्हि तत्र बहुव्रीहिसमासः। उत्तरपदस्य अन्तिमपदस्य यदि स्वरः भवति तर्हि कर्मधारयसमासः इति निर्णयः। अतः अत्र स्वरज्ञानेन सः निश्चेतुं शक्नोति अत्र अवश्यमेव बहुव्रीहिसमासः ग्राह्यः। यस्यां गवी स्थूलपृशति नाम स्थूलबिन्दवः सन्ति तादृशी गौः एव स्वीकरणीया इत्येव निर्णयः अभवत्। अतः एवं सन्देहनिवारणार्थं व्याकरणम् अवश्यं
अध्येयमेव इति निर्णयः कृतः। वयं तदग्रिमम् अन्तिमं च प्रधानप्रयोजनं पश्यामः। तत्र उच्यते कः विषयः इत्युक्ते भोः एवं सन्देहनिवारणार्थं नाम स्वरज्ञानं यस्य अस्ति स एव तादृशनिर्णयं कर्तुं शक्नोति। अतः व्याकरणम् अवश्यम् अध्येयम् इति तत्र पञ्चविधप्रधानप्रयोजनानि प्रतिपादितानि। एतानि वेदस्य वेदार्थस्य च साक्षात् सम्बन्धः अत्र वर्तते। अतः एतानि प्रधानानि इति तत्र उक्तानि। ततः पश्चात् त्रयोदश प्रयोजनानि प्रतिपादितानि वर्तन्ते। ते सुराः इत्यादि तत्र वचनानि दृश्यन्ते। ते सुराः, दुष्टशब्दः इत्यादिकं। तत्र वयं कतिपय प्रयोजनानां विषये किञ्चिदिव चिन्तनं कुर्मः। पूर्वं राक्षसाः देवताभिः सह निरन्तरं युद्धं कुर्वन्ति स्म। तादृशसन्दर्भे एकदा ते असुराः किं कृतवन्तः इत्युक्ते हेलयो हेलय इति पराबभूवुः। हेलय हेलय इति कथयन्तः पराभवं प्राप्तवन्तः। प्रायः यज्ञसन्दर्भे एव एतादृशदोषान् कृतवन्तः इति मन्ये। यतोहि सामान्यतः लौकिकप्रयोगेषु यदि वयं दोषं कुर्मः तत्र पराभवसदृशपापं न स्यात्। यज्ञे तत्रापि काम्यकर्मसु यदि दोषः भवति, अक्षरदोषो वा मात्रादोषो वा स्वरदोषः वा यत्किमपि वा भवतु, तस्य अनर्थः महान् भवति। तद्विषयेपि एतदग्रे वयम् उदाहरणानि द्रष्टुं शक्नुमः। एते राक्षसाः किम् अकुर्वन् हेलयो हेलय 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 इति कथयन्तः पराभवं प्राप्तवन्तः इत्युक्ते एते आह्वानं कुर्वन्तः सन्ति, आह्वयन्तः सन्ति, सम्बोधनं कुर्वन्तः सन्ति देवताः उद्दिश्य। किमिति? हे अरयः, हे शत्रवः इति वक्तव्यं। हे अरयः, हे अरयः इति वक्तव्ये सति ते हेलय हेलय इति उक्तवन्तः। किमर्थम् एवम् अवदन् इत्युक्ते तत्र उच्यते एते हे अरयः इति स्थाने हे इति सम्बोधनं, तस्मिन् स्थाने वस्तुतः हे इति प्लुतः वक्तव्यः। वयं दूराद्धूते च दूरे विद्यमानानाम् आह्वानसन्दर्भे वयं लोके अपि दीर्घस्वरं कुर्मः, इत्युक्ते मात्रात्रययुक्तस्वरं कुर्मः। एते हे इति उच्चारणं कृत्वापि झटिति अरयः इत्यत्र ते सन्धिं कृतवन्तः। वस्तुतः तत्र हैहे प्रयोगे हैहयोः इति सूत्रेण तत्र प्रकृतिभावः करणीयः, नाम सन्धिः तथा न करणीया। किन्तु एते किम् अकुर्वन् इत्युक्ते तत्र पूर्वरूपसन्धिं कृतवन्तः। ते एतत् सर्वं न जानन्ति, ते व्याकरणमेव न जानन्ति, कथं वा सन्धिविषये तेषां ज्ञानं। तथापि एवम् अभवत्, तत्र पूर्वरूपः प्राप्तः, तत्र हेलय इति अभवत्। वस्तुतः हेरय इति वा भवितव्यम्। एते द्वितीयमपि दोषम् आचरितवन्तः। रेफस्य स्थाने र इति अक्षरस्य स्थाने ल इति उच्चारणं कृतवन्तः। किमर्थं कृतवन्तः इत्युक्ते ते उच्चारणे तथा श्रद्धां न वहन्ति, ते न जानन्ति, एवं न वक्तव्यम् इत्यपि न जानन्ति। अतः तत्र अरयः इति वक्तव्ये अलयः इति ते उच्चारणं कृतवन्तः। एतत् म्लेच्छोच्चारणमिति उच्यते, अस्पष्टोच्चारणं। ये म्लेच्छाः भवन्ति अथवा ये एतादृश उच्चारणं कुर्वन्ति लोके ते गौरवं न प्राप्नुवन्ति। यज्ञादिषु यदि एतादृश दोषान् आचरन्ति अवश्यं दुष्फलं प्राप्नुवन्ति। अतः असुराः म्लेच्छाः भूताः,
अतः न म्लेच्छितवै नापभाषितवै इति भाष्यकारः वदति। वयं म्लेच्छाः न भवेम, वयम् अपभाषणम् अपशब्दोच्चारणं न कुर्मः। तर्हि कः उपायः? व्याकरणं सम्यक् ज्ञात्वा वयं शुद्धाः भूत्वा साधूच्चारणं वयं कुर्मः, तदा वयं गौरवं प्राप्नुमः। यज्ञादिषु च यदपेक्षितमस्ति तादृशं फलं प्राप्तुं शक्नुमः इति भाष्यकारः अवोचत्। इदानीम् एतदग्रिमप्रयोजनविषये किञ्चित् पश्यामः। दुष्टः शब्दः इति। दुष्टशब्दस्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाह स वाग्वज्रं यजमानं हिनस्ति यथेन्द्रशत्रुः स्वरतोपराधात् इति एकः श्लोकः तत्र उक्तः। एतस्य श्लोकस्य मूलं वस्तुतः शतपथब्राह्मणे अस्ति। अहम् एकवारम् एतद् दृष्ट्वा भवतां कृते निवेदयामि। अत्र शतपथब्राह्मणे एवमुक्तमस्ति, अथ यदब्रवीत् इन्द्रशत्रुर्वर्धस्व इति तस्मादु हि एनम् इन्द्रः एव जघान इति। एतत् शतपथब्राह्मणस्य मन्त्रः। तस्मात् एतत् अयं विषयः स्वीकृतः अस्ति। अत्र किमभवत् इत्युक्ते अत्रापि एका कथा वर्तते। पूर्वं त्वष्टा इति प्रजापतिः बभूव आसीत्। तस्य विश्वरूपः इति कश्चन पुत्रः आसीत्। सः विश्वरूपः असुराणाम् अनुकूलः आसीत्, असुरानुकूलः आसीत्। सः यज्ञादिषु देवताभ्यः हविः ददाति स्म, तस्मिन्नेव सन्दर्भे राक्षसेभ्योऽपि ददाति स्म। तत्तु ज्ञात्वा इन्द्रः किमकरोत्, तस्य शिरसः कर्तनम् अकरोत्। सः मृतः विश्वरूपः। तेन अत्यन्तं दुःखितः अभवत् त्वष्टा। सः सङ्कल्पं कृतवान्, इन्द्रः मम पुत्रस्य हन्ता अभवत्, अतः अहं तं हन्मि, तस्य मारणं करोमि इति विचिन्त्य सः एकम् आभिचारिकयज्ञस्य आरम्भम् अकरोत्। इन्द्रं हन्तुं समर्थः पुत्रः मम भवेत् इति तस्य सङ्कल्पः आसीत्। तस्मिन् सन्दर्भे एकः महान् दोषः सञ्जातः। दोषः लघु एव, किन्तु तस्य परिणामः विपरिणामः अभवत्। तदा किमभवत् इति चिन्त्यमाने तत्र उच्यते, दुष्टशब्दः स्वरतो वर्णतो वा मिथ्याप्रयुक्तः न तमर्थमाह। इत्युक्ते काम्यकर्मसु यदि एकमात्रालोपः, स्वरलोपः, अक्षरलोपः भवति चेत् कदाचित् विरुद्धार्थमपि ददाति, विरुद्धफलं प्राप्नोति। सः यत् कर्तुम् इच्छति, यत् प्राप्तुम् इच्छति तदवश्यमेव न प्राप्नोति, न तावदेव विरुद्धं फलमपि प्राप्नोति। अतस्तावत् तत्र किमभवत् इत्युक्ते इन्द्रशत्रुर्वर्धस्व इति मन्त्रस्य प्रयोगः आसीत्। तत्र इन्द्रशत्रुः इति समासः। तत्र पूर्ववत् द्विधा समासः शक्यते। इन्द्रः शत्रुः यस्य सः इति बहुव्रीहि समासः अपि शक्यते, तथैव कर्मधारयसमासः अपि शक्यते। तत्र शत्रुः इत्युक्ते शातयति इति शत्रुः, संहारसमर्थः इति वयं स्वीकर्तुं शक्नुमः। तत्र सः शत्रुः इति उत्तरपदस्य उदात्तस्वरः तेन कल्पनीयः आसीत्। तदा इन्द्रसंहारसमर्थः पुत्रः सः उत्पद्यते स्म, किन्तु अज्ञानवशात् एतेन इन्द्रशब्दस्य उदात्तस्वरः कल्पितः। तेन बहुव्रीहि समासयुक्तः अर्थः तत्र आगतः। तदा किमभवत्, इन्द्रः शत्रुः इत्युक्ते मारणसमर्थः, शातयति इति शत्रुः।
यस्य सः वर्धस्व इति। इत्युक्ते अग्निमुद्दिश्य सः वदति, हे अग्ने त्वम् इन्द्रशत्रुः भूत्वा वर्धस्व, वृद्धिं गच्छ इति तस्य सङ्कल्पः। इदानीं कः अर्थः आगतः? इन्द्रस्य शत्रुः नाम इन्द्रः यस्य मारयिता भवति तादृशः भवतु। इन्द्रेण यः शातयिता भवति नाम मृतः भवति तादृशः पुत्रः भवतु, तथा अनुगृह्णातु इत्यर्थः समागतः। तेन कारणेन तस्य वृत्रः इति कुमारः पुत्रः सञ्जातः, किन्तु सः इन्द्रं न मारितवान्, अपि तु इन्द्रेण मारितः भवतु। किमर्थं? स्वरतः अपराधात्। इन्द्रः शत्रुः अभवत्, इन्द्रः शातयिता अस्य अभवत्, अस्य इत्युक्ते वृत्रस्य अभवत्। अतः स्वरदोषवशात् अनर्थः सञ्जातः। अतः यः व्याकरणं जानाति स एव स्वरविधानं जानाति, सम्यक् स्वरान् प्रयोक्तुं शक्नोति। अतः स्वरतः अपराधः यथा न स्यात् तथा कर्तुं व्याकरणस्य अध्ययनम् अवश्यं करणीयमिति। एतदनन्तरप्रयोजनविषये इदानीं चिन्तनं कुर्मः। भोः यत् अधीतम्, अत्र एकः श्लोकमेकं वदति, अहं पठामि। यदधीतमविज्ञातं निगदेनैव शब्द्यते, अनग्नाविव शुष्केन्धो न तज्ज्वलति कर्हिचित् इति। अत्र अस्मिन् श्लोके वदति, भोः इन्धनं कदा ज्वलति इत्युक्ते अग्निः यत्र अस्ति तत्र भवान् शुष्कम् इन्धनं स्थापयति चेत्, शुष्ककाष्ठादिकं स्थापयति चेत् ज्वलति। अग्निः यत्र नास्ति तत्र भवान् शुष्क इन्धनानि बहूनि स्थापयति चेदपि किमपि प्रयोजनं न भवति। तथैव भवान् वेदादीन् अध्ययनं करोति चेदपि यदि तस्य अर्थं न अवगन्तुं शक्नोति, न अधीते, अवगमनं न भवति, तेन लाभः कोऽपि न भवति। कथम् इत्युक्ते यत्र अग्निः नास्ति तत्र इन्धनं संस्थाप्य यथा प्रयोजनं न भवति, तथा अर्थज्ञानेन विना अधीतं सर्वं व्यर्थमेव भवति, प्रयोजकं न भवति। अतः अर्थज्ञानार्थं व्याकरणमाश्रयणीयम् इति पतञ्जलेः महाभाष्यस्य अभिप्रायः। भोः मित्राणि, इदानीम् एतदनन्तरम् एतदग्रिमविषये किञ्चिदिव चिन्तनं कुर्मः। अविद्वांसः इति आरम्भं करोति। एतत् तस्य वचनस्य आरम्भपदम् इति वक्तुं शक्नुमः। अविद्वांसः किं कुर्वन्ति? प्रत्यभिवादे नाम्नः येन प्लुतिं विदुः कामं तेषु तु विप्रोष्य स्त्रीष्विव अयम् अहं वदेत्। एकः आचारः पूर्वम् आसीत्, इदानीमपि अनुवर्तयितुं शक्नुमः। किमित्युक्ते गुरुः वर्तते, शिष्यः समागत्य अभिवादनं करोति, स्वस्य गोत्रादिकं श्रावयति, तथैव राजेशशर्माहं भोः अभिवादये इत्यादि स्वनामधेयमपि वदति। तादृशसन्दर्भे गुरुः प्रत्युत्तरं ददाति, तदेव प्रतिवादनम् अथवा प्रत्यभिवादनम् इति उच्यते। अभिवादनं प्रत्यभिवादनम्। अभिवादनम् उद्दिश्य गुरुः यत् प्रतिस्पन्दं करोति तत् नाम आशीर्वचनं वदति। आयुष्मन् भव राजेश इति सः प्लुतस्वरं करोति। यः गुरुः जानाति स एव करोति। यः एतादृशविचारान् अथवा एतादृशसम्प्रदायं न जानाति तस्य समीपे स्वस्य नाम न उच्चारणीयम्। अहमस्मि भोः अभिवादये इत्येव वक्तव्यम् इति कश्चन आचारः निर्दिष्टः। किमर्थं? स्वस्य नामोच्चारणम् उच्यते चेत्, नामोच्चारणं क्रियते चेत् सः प्रत्यभिवादे प्लुतं कर्तुं जानीयात्।
सः यदि न जानाति तादृशः कोऽपि अस्ति स्वस्य वचनस्य नाम्नः कथनस्य अपेक्षा नास्ति। ये न जानन्ति ते एव तथा व्यवहरन्ति, नाम प्लुतं कर्तुं न जानन्ति इति तत्र उद्देश्यमस्ति। वयं सामान्यव्यवहारमपि इदानीन्तनं पश्यामः। वयं जन्मदिवसादिसन्दर्भेषु ज्येष्ठानां समीपं गच्छामः, तदा नमस्कारं कुर्मः, तेभ्यः वयम् आशीर्वचनमपि प्राप्नुमः, तत् अभिवादनं। तदेव मार्गादिषु प्रयाणादिसन्दर्भेषु परिचिताः वा ज्येष्ठाः वा अस्माकं पुरतः समायान्ति, तादृशसन्दर्भे वयं विस्तृततया अभिवादनं न कुर्मः। वयं स्थित्वा एव कदाचित् हस्तद्वयं योजयित्वा नमस्कारं कुर्मः। तादृशसन्दर्भे अस्माकं नामादिकं न वदामः। तदा तेपि तथैव प्रतिवादनं कुर्वन्ति, इत्युक्ते प्रत्यभिवादनं कुर्वन्ति। वयं नमस्कारः इति वदामः चेत् तेपि नमस्कारः इत्येव वदन्ति। ततोधिकं कर्तुं वा वक्तुं वा तत्र अवसरः नास्ति। अतः अस्माभिः ज्येष्ठानां समीपे अस्माकं जन्मदिवसादिषु यथा वयम् आशीर्वचनं प्राप्नुमः, तादृशसन्दर्भे प्लुतसहित आशीर्वचनप्रक्रिया पूर्वमासीत्। अतः तादृशसन्दर्भे वयम् अस्माकं नाम यदस्ति तस्य उच्चारणं कृत्वा नमस्कारं कुर्मः। एतादृश आचारविषयं कः जानाति इत्युक्ते वैयाकरणः एव जानाति। किमर्थं धर्मशास्त्रादिषु एतादृशश्लोकाः न सन्ति वा? सन्त्येव, किन्तु प्लुतादिस्वरविषये कः जानाति? अत्र प्लुतः करणीयः, टेः प्लुतः करणीयः इति अस्ति। तत्र टी इति संज्ञा तु व्याकरणे एव अस्ति, प्लुतः स्वरः तु व्याकरणे एव अस्ति। अतः यद्यपि सः धर्मशास्त्रं जानाति तथापि व्याकरणमपि जानीयात् इति तस्य आशयः। अस्तु, वयं विषयान्तरं प्रविशामः, प्रयोजनान्तरं पश्यामः। यो वा इमां पदशः स्वरशः अक्षरशश्च वाचं विदधाति सः आर्त्विजीनो भवति इति। इत्युक्ते यः स्वरशः पदशः अक्षरशश्च वाचं विदधाति, वाक्प्रयोगं कर्तुं शक्नोति, समर्थः अस्ति, सः आर्त्विजीनः भवति। आर्त्विजीनः इत्युक्ते कः इत्युक्ते यः यज्ञं कर्तुं समर्थः, कारयितुं च समर्थः। इत्युक्ते यजमानी अपि आर्त्विजीनः इत्युच्यते। यः यज्ञं कारयति, पुरोहितः, याजकः, सोऽपि आर्त्विजीनः इत्युच्यते। यः व्याकरणं सम्यक् जानाति सः सम्यक् मन्त्रोच्चारणं यथावश्यकं तथा विपरिणामं कृत्वा कर्तुं समर्थः। यः व्याकरणं न जानाति सः किं वा वदेत्? कण्ठस्थीकृतान् मन्त्रान् एव वदति। यत्र मन्त्राणां विपरिणामः करणीयः तत्र कर्तुं सः समर्थः न भवति। अतः याजकः वा यजमानो वा भवितुम् अवश्यं व्याकरणं सम्यक् अध्येयम्। अतः भोः, वेदं ये अधीतवन्तः ते भवन्तः व्याकरणमध्ययनं कुर्वन्तु इति तस्मिन् सन्दर्भे पतञ्जलिः उपदेशम् अकरोत्। इदानीं पश्यतु, वेदस्य विषये तथैव व्याकरणस्य विषयेपि वैशिष्ट्यान् वक्तुं सः प्रारभते पतञ्जलिः। किमिति? औपनिषदः मन्त्रः कश्चन वर्तते। चत्वारि शृङ्गा त्रयो अस्य पादाः द्वे शीर्षे सप्तहस्तासो अस्य, अनन्तरं त्रिधा बद्धो वृषभोरोरवीति इत्यादिकं। महो देवो मर्त्यागुम् आविवेश इति वदति। अत्र पश्यन्तु भवन्तः, अत्र विशेषम् अहं वदामि। उपनिषत्सम्बद्धः अयं मन्त्रः, उपनिषन्मन्त्रः। तस्य विशिष्टम् अर्थं प्रतिपादयति एषः महर्षिः। किमिति इत्युक्ते तत्र विवरणं वदति, चत्वारि शृङ्गाः। अत्र कश्चन वृषभः अस्ति, सः
रौति नाम शब्दशीलः, नाम शब्दं करोति। वृषभः अवश्यं शब्दं करोत्येव। अत्र शब्दस्वरूपः वृषभः वर्तते, तस्य शृङ्गचतुष्टयमस्ति, 4 शृङ्गाः। ते के शृङ्गाः इत्युक्ते सः अत्र वदति 4 पदजातानि नाम आख्यात उपसर्गनिपाताः इति। नाम आख्यात उपसर्गनिपाताश्च इति। नाम इत्युक्ते वयं सामान्यतः अत्र वक्तव्यम् इत्युक्ते सुबन्ताः, निपाताः सुबन्ताः, आख्याताः इत्युक्ते तिङन्ताः, अनन्तरम् उपसर्गाः प्रापर इत्यादयः, अनन्तरं निपाताः। निपाताः इत्युक्ते येषां व्युत्पत्तिः न वक्तुं शक्यते अथवा नोक्तं। पदजातानि, पदसमूहः 4विधः: सुबन्ताः, तिङन्ताः, उपसर्गाः तथैव निपाताः इति। एते अस्य वृषभस्य 4 शृङ्गाः, 4 शृङ्गाः। 3 अस्य पादाः, एतस्य पादत्रयमस्ति। भूतभविष्यत् वर्तमानकालाः एव अस्य पादाः। 3 अस्य पादाः। 2 शीर्षे, तस्य शीर्षद्वयमस्ति। किं नित्यम् अनित्यम् इति। तत्र नित्यं कार्यरूपं, कार्यरूपम् इति अनित्यम् इत्यर्थः। नित्यम् अनित्यम् इति शब्दः नित्यः अनित्यः इति 2विधः। वयं यद् उच्चारणं कुर्मः मुखात् सः अनित्यः, झटिति एव नश्यति। किन्तु नित्यः अपि शब्दः अस्ति, तस्य तरङ्गाः, प्रभावः इत्यादयः नित्याः सन्ति। तद्विषये महान् विचारः, स्फोटविषये महान् विचारः कृतः। तत्र इदानीं सः विषयः अप्रस्तुतः। अतः शब्दः नित्यः अनित्यः इति 2विधः। अतः 2 शीर्षे अस्य वृषभस्य वर्तते। तथैव सप्तहस्तात्मकः अयं, सप्तहस्तात्मकः अयं वृषभः। 7 विभक्तयः एव हस्ताः अस्य वृषभस्य। अनन्तरं 3 स्थानेषु बद्धः, 3धा बद्धः अयं वृषभः। अयं सामान्यवृषभः नास्ति, 3धा प्रकारत्रयेण बद्धः अस्ति। तत् किम् इत्युक्ते वदति उरसि कण्ठे शिरसि इति। अनन्तरम् उरसः स्थाने, कण्ठस्थाने शिरसि इति। वयम् एवमपि वक्तुं शक्नुमः, वयं शब्दान् मन्द्रस्वरेण उच्चारणं कुर्मः, मध्यमस्वरेण उच्चारणं कुर्मः, तीव्रस्वरेणापि उच्चारणं कुर्मः। अतः 3धा बद्धः अयं शब्दः इति वक्तुं शक्यते। तादृशः वृषभः रोरवीति। रौति शब्दकर्म इत्युक्ते शब्दं करोति। तादृशः वृषभः अस्मासु भवतु, तस्य सान्निध्यम् अस्मासु भवतु। अतः महादेवो मर्त्यागुम् आविवेश। तादृशः महादेवः इत्युक्ते शब्दः अस्मासु नित्यं तिष्ठतु, तादृशसान्निध्यं भवतु, सायुज्यं भवतु इति अस्य आशयः। इत्युक्ते तादृशः शब्दः, विशिष्टः शब्दः, भगवत्स्वरूपः अस्मत्समीपे भवतु। वयं तस्य सामीप्ये भवेमः, तदनुग्रहीताः भवेमः। अतः व्याकरणाध्ययनेनैव एतत् सिद्ध्यति। तादृशशब्दस्वरूपस्य ज्ञानम् इत्युक्ते 7 विभक्तीनां, 4विध पदसमूहानाम् एतादृशज्ञानं कथं वा सिद्ध्यति? केवलं व्याकरणवशादेव सिद्ध्यति। अतः तादृशः महादेवः अस्माकम् अधीने भवतु इति तस्य आशयः। इदानीं च एतस्य विवरणं किञ्चित् अग्रे सः सूचयति। 4 वाक्परिमिता पदानि तानि विदुर् ब्राह्मणा ये मनीषिणः गुहात्रीणि निहिता नेङ्गयन्ति तुरीयं वाचो मनुष्याः वदन्ति इति। अत्र सामान्यतः परा, पश्यन्ति, मध्यमा, वैखरी इति वाक् 4 स्थानेषु भवति। मनुष्याः इत्युक्ते सामान्याः वयं किं कुर्मः? वैखरी वाक्प्रयोगं कुर्मः। तुरीयं वाचं मनुष्याः वदन्ति, नाम वैखर्या एव व्यवहारं कुर्वन्ति, ते तदेव जानन्ति। परा, पश्यन्ति, मध्यमा एतासां
ज्ञानं मनुष्याणां न भवति। किन्तु यः सम्यक् ज्ञाता अस्ति, ज्ञानी अस्ति, वागुपासनां करोति, सः तासामपि ज्ञानं नाम तेषां सम्यक् ज्ञानं प्राप्नोत्येव। तत्र चतुर्विधानामपि वाक्समुदायानां सम्यक् सः ज्ञानं प्राप्तुं शक्नोति। तस्य अनुग्रहः तस्मिन् अवश्यं भवति। यः वाग् उपासनां करोति स एव परापश्यन्ति मध्यमादीनामपि ज्ञानं सः प्राप्तुं शक्नुवन्ति। ते तानि न नेङ्गयन्ति, इत्युक्ते गूढानि वा गोपितानि वा न भवन्ति, ते प्रत्यक्षाणि भवन्ति इति तस्य आशयः। अनन्तरञ्च वदति उतत्वः इति। भोः, सामान्ये लोके व्यवहारे वयं पश्यामः, चूर्णादिकं तण्डुलचूर्णादिकं वयं शुद्धं कुर्मः। चालन्यां स्थापयित्वा वयं तस्य कम्पनेन शुद्धं कुर्मः। तत्र विद्यमानतुषादिकं दूरीकुर्मः। तथैव अन्यविधकल्मषानपि दूरीकुर्मः। तथैव व्याकरणशास्त्रेण अस्माकं प्रयोगेषु विद्यमानान् दोषान् वयं दूरीकर्तुं शक्नुमः। साधुशब्दप्रयोगान् वयं कर्तुं शक्नुमः। अतः सः वदति उतत्वः पश्यन्न ददर्श वाचं उतत्व शृण्वन् न शृणोत्येनाम् उतोत्वस्मै तन्वं विसस्रे जायेव पत्य उशती सुवासाः इति रमणीयमेकं श्लोकं वदति। अत्र तावत् यः चालन्यां चूर्णादिकं संस्थाप्य शुद्धं करोति, तथैव अपशब्देभ्यः सः साधुशब्दान् ज्ञातुं शक्नोति, तादृशः अत्यन्तं योग्यः भवति। यदि सः न जानाति तर्हि शृण्वन्नपि न शृणोति। शब्दान् शृणोति, किन्तु अत्र साधुशब्दः कः अपशब्दः कः इति ज्ञानं तस्य न भवति। पश्यन्नपि न पश्यति, पश्यन्नपि दृष्ट्वापि सः ज्ञातुं न शक्नोति। अतः सः यदि व्याकरणं जानाति तर्हि वागेव एतस्य समीपम् आगच्छति। कथम् इत्युक्ते सुवासा सतीव। पत्नी यथा पतेः समीपं सन्तोषेण आनन्देन समागच्छति, तथैव वागपि सम्यक् यः शब्दान् जानाति तस्मै आत्मानं विवृणोति, प्रत्यक्षं करोति। तस्य पुरतः स्वस्य सर्वविधं वैभवम् अथवा स्वस्य लक्षणं तस्य पुरतः स्थापयति। सः शब्दं सम्यक् अवगन्तुं शक्नोति, तस्मै सुज्ञानं भवति इति प्रतिपादनम् अत्र कृतमस्ति। तथैव इतोपि विशेषाः उक्ताः। तेषु सर्वत्र अपि वैयाकरणानां वैशिष्ट्यं प्रतिपादितं वर्तते। अनन्तरञ्च सामान्यव्यवहारे अपि व्याकरणस्य प्रयोजनमस्ति इति सः प्रतिपादयित्वा दशम्यां पुत्रस्य इति, इत्युक्ते नाम जातकर्मादिसन्दर्भेषु अथवा नामकरणादिसन्दर्भेषु नामकरणं कुर्वन्ति। तत्र धर्मशास्त्रे बहुविधविषयाः उक्ताः। तत्र तद्धितान्तनाम न स्थापनीयम् इति अस्ति। तद्धितविषये को वा जानाति। अतः यः वैयाकरणः स एव तद्धितविषये ज्ञातुं शक्नोति। अतः तादृशः तद्धितान्तनामानि पुत्रेभ्यः न स्थापयति। अतः एतादृशलौकिकप्रयोजनमपि अस्ति इति वदति। अनन्तरञ्च यज्ञादिषु ये स्वरलोपादिकं कुर्वन्ति तद्निवारणार्थं प्रायश्चित्तरूपेण सारस्वतयागः करणीयः इत्यस्ति। यदि अपशब्दप्रयोगः एव न क्रियते तर्हि सारस्वतयष्टेः निर्वहणस्य अपेक्षा एव न भवति। अतः वयं तादृशम् उत्तमां स्थितिं प्राप्तुम् अवश्यमेव व्याकरणाध्ययनं कर्तुं शक्नुमः इति तस्य
अभिप्रायः। तथैव वाक् दैवी वाक् भवति, नाम दैविका भवति। तादृश वाग्देवतायाः अनुग्रहः अस्माभिः अवश्यं प्राप्तव्यः। तादृशी वाग्देवी अस्मासु तिष्ठेत्। अतः सः पतञ्जलिमहर्षिः वदति, वाक् सप्तविधप्रवाहयुक्ता अस्ति। नाम सा वाक् यथा सप्तसिन्धवः सन्ति तथा सप्तविभक्तिषु प्रवहति। तादृशी वाक् अस्मासु प्रवहेत्। तथा कर्तुम् अस्माभिः अवश्यमेव व्याकरणम् अध्येयम् इति पतञ्जलिमहर्षिः बहुधा व्याकरणाध्ययनस्य प्रयोजनम् अवोचत्। एतानि प्रयोजनानि स्पष्टतया अत्यन्तविशदतया पतञ्जलिमहर्षिणा महाभाष्ये प्रथमाह्निके उपदिष्टानि वर्तन्ते प्रयोजनानि। अनन्तरञ्च इदानीन्तनकाले संस्कृतव्याकरणस्य अध्ययनेन किं प्रयोजनम् इति विषये अस्माभिः विशेषतया चिन्तनं करणीयम्। यतो हि पूर्वतनाः सर्वे अपि अत्यन्तं धार्मिकाः भूत्वा तत्रापि चतुर्षु पुरुषार्थेषु मोक्षः एव परमपुरुषार्थः इति मत्वा प्रवर्तितवन्तः, व्यवहृतवन्तः। किन्तु वयं चतुर्षु पुरुषार्थेषु प्रथमपुरुषार्थम् अन्तिमपुरुषार्थञ्च परित्यज्य मध्यमपुरुषार्थद्वयं स्वीकृत्य यद् वयम् इदानीं व्यवहरन्तः स्मः, एतादृशकाले संस्कृतव्याकरणस्य किं प्रयोजनम् इति चिन्तनीयं भवति अस्माभिः। अनन्तरञ्च इदानीं वेदात् वयं बहु दूरं समागताः स्मः। वेदोपकारकत्वतया नाम वेदार्थज्ञानार्थम् उपदिष्टं व्याकरणम्, अत एव वेदाङ्गत्वं व्याकरणस्य। इदानीं वयं वेदम् अनधीत्येव व्याकरणं पृथक् पठामः। सर्वाणि वेदाङ्गानि अपि तथैव पठन्तः स्मः। एतादृशसन्दर्भे वयं किं कर्तुं शक्नुमः? व्याकरणात् किं वा प्रयोजनं प्राप्नुं शक्नुमः? लोकाय कथं व्याकरणात् उपकारः भवति? इदानीन्तनव्यवहारे कथं व्याकरणम् उपकरोति इति विषये अस्माभिः अवश्यमेव चिन्तनं करणीयं। वयं सर्वे तादृशमपि चिन्तनं कुर्मः। इहं परं च चिन्तयन्तः शुभं प्राप्नुमः। सर्वेभ्यः शुभमस्तु। अत्रैव अहं विरमामि। सर्वेभ्यः भवद्भ्यः धन्यवादः। नमो नमः।